यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्विमातुराय नमः ॐ द्विमुकाय नमः ॐ प्रमुकाय नमः सम्मुखाय नमः ॐ कृतिने नमः ॐ सुप्रदीपाय नमः ॐ सुकनिदये नमः ॐ सुराध्यक्षाय नमः ॐ सुरारिज्ञाय नमः गणपतये नमः ॐ मान्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजठराय नमः ॐ शिख्रवाय नमः ॐ महोदराय नमः ॐ मत्कुटाय नमः य नमः ॐ प्राज्ञाय नमः ॐ विघ्नकर्त्रे नमः ॐ विघ्नहन्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराटपये नमः ॐ श्रीपतये नमः ॐ वाक्कतये नमः ॐ श्रृङ्गारिणे नमः ॐ आश्रितवत्सलाय नमः ॐ शिवप्रियाय नमः ॐ शीघ्रकारिणे नमः शाश्वताय नमः ॐ बलाय नमः ॐ बलोत्थिताय नमः ॐ भवात्मजाय नमः ॐ पुराणपुरुषाय नमः ॐ पूष्णे नमः ॐ तिरिणे नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मकृते नमः ॐ चामिकरप्रभाय नमः ॐ सर्वाय नमः सर्वप्यास्याय नमः ॐ सर्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ते य नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ पुराकुमारकुरवे नमः ॐ अक्षोव्याय नमः ॐ कुञ्जरासुरपय नमः प्रियाय नमः ॐ कान्तिमते नमः ॐ धृतिमते नमः ॐ कामिने नमः ॐ कमितत्तवनप्रियाय नमः ॐ ब्रह्मचारिणे नमः भुवे नमः ॐ जिष्णवे नमः ॐ विष्णुप्रियाय नमः ॐ भक्तजीविताय नमः ॐ जीतमन्मताय नमः ॐ ऐश्वर्यकरुणाय नमः जायसे नमः ॐ यक्षकिन्नेरसेविताय नमः ॐ गङ्गासुताय नमः ॐ गणाधीशाय नमः ॐ गम्भीरनिनदाय नमः ॐ वटवे नमः ॐ अपिष्टवरदायिने नमः ॐ ज्योतिषे नमः ॐ भक्तनिधये नमः ॐ पावगम्याय नमः ॐ मङ्गलप्रदाय नमः ॐ अवक्ताय नमः ॐ कृतपराक्रमये नमः ॐ सत्यधर्मिणे नमः ॐ सुकये नमः ॐ सरसाम्बुनिधये नमः ॐ महेशाय नमः ॐ दि्याङ्गाय नमः ॐ मणिकिङ्किनि मेकालाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सैष्णवे नमः ॐ सततोत्थिताय नमः ॐ विघातकारिणे नमः ॐ विश्वकृषे नमः ॐ विश्वरराक्षकृते नमः ॐ कल्याणगुरवे नमः ॐ उन्मत्तवेषाय नमः ॐ अपराजिते नमः ॐ समस्तजगदाधाराय नमः ॐ सर् ैश्वर्यप्रदाय नमः ॐ आक्रान्तचिदचिप्रभवे नमः ॐ श्रीविघ्नेश्वराय नमः श्रीगणेश अष्टोत्तरशतनामावसम्पूर्णम्